हरिः ओम शांति शांति शांति। श्रीशैलेशदयापात्रं धीमत्यादिगुणानमं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। हरिः ओं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य धीरवक्ताद्यः पारिषद्यः पराशरं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे ब्रह्मविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मदः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषाशतोऽत्यदा तमेव चाचयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमंसंश यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महान् सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो वदः। यद्भक्ता पुण्डरीकाक्षं तवैरचिन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महान् ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतानां योगः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणो बालभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि भक्ष्यामि भूतये। विष्णो नाम सहस्रस्य वेदव्यासो महांशिः छन्दोऽनुष्टुप्तथा देव भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं शक्तिर्देवकिनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं धिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। ॐ अस्य श्रीविष्णोर्विसहस्रां सूत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् श्री अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवामृतबीजम् देवकी नन्दनः षष्ठैः शक्तिः उद्भवः सोमनो देवेति परमो मन्त्रः शङ्खभृन्दकी चक्रीति नीलकम् शाङ्गन्वागदाद इत्यस्त्रम् तथाङ्गपाणिरक्षोप्रतिनिधम् त्रिसामसामसामेति कवचम् आनन्दं परब्रह्मेति योनिः। ऋतुस्दर्शनकाल इति दिग्बन्धः। श्रीविश्वरूपधिध्यानम् श्रीमन्नारायणकङ्करिरूपे श्रीविष्णुसस्मा पाठे विनियोगः। ॐ भवाय नमः। ॐ क्षोभणाय तर्जनीभ्यां नमः। ॐ देवाय मध्यमाभ्यां नमः। ॐ उद्भवाय नामिकाभ्यां नमः। ॐ शोभनाय कनिष्ठिकाभ्यां नमः। ॐ देवाय करतलगर्भिष्ठाभ्यां नमः। सुहृदा सुमुखा सूक्ष्मा ज्ञानाक्रियाय नमः। सहस्रमूर्धा विश्वात्मा ऐश्वर्याय सरसे स्वाहा। सहस्राशि सप्तजीवा सप्तेशिका जैव षट् सामसामसामीति बलाय संचायहम्। निद्राभ्यामोषणाङ्गनवागति वीर्यास्त्राय ध्यानम् क्षीरोदनवतप्रदेशे शुचिमणिविलसैकटैर्मभिदानां मालाजप्तासनस्तास्फटिकमणिनिधैर्मौक्तिकैर्वन्दिताङ्गः शुभ्रे दप्रेरदप्रेरोपरिविरजमुद्गतीयूषपरजैः राजन्देनः पुण्याधरिजिगतासंहपाणमुकुन्दः गोपादैत्यनाभिर्वेदस्वर्णचन्द्रसूर्यौ जनेन्द्रे कर्णावासाशिरोजमुदहनयस्य वासैमब्धि अन्तस्थं यस्तविश्वं सुर्नर्खड्गो गोन्दरवदत्यैश्चित्रं रं रं विधेतं त्रिमलोषं विष्णुमीशं नमामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तमकमलनयनं योगिविरधानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं वीरकौशेयवासं श्रीवत्साङ्गं कौस्तुभोर्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। शङ्खचक्रं सकिरीटकुण्डलं सपीतवक्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। कायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामायताक्षमलङ्कृतं चन्द्रार्णं दरबाहुं श्रीवत्साङ्कितवचसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विष्णुं विष्णुर्वषत्कारो भूतभव्यभवद्भवो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययपुरुषः साक्षी चित्रज्योक्षर एव च योगो योगविधां नेता प्रधानो पुरुषेश्वरः नारसिंहभो श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वश्वस्तानुर्भूताधिर्द्रव्यः सम्भवो भावनो भरता भ्रवो भ्रवुरीश्वर स्वयम्भू शम्भुरादित्य पुष्कराक्षो भास्वः अनादिनिधनो दाता विधाता भास्वरोत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभो विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तविरो ध्रुवः अग्राय शाश्वतः कृष्णो लोहिताक्ष मृदगणः प्रभूतसद्गुप्ताम पवित्रं मङ्गलं परम् ईशाना प्राणदा प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शग्निरात्मा स्वेष शरणं शर्म विश्वरेता प्रजामः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धि सर्वा सुरक्षिता वृषागतिर्मेयात्मा सर्वयोगिविनिसृतः असुर्वसुर्मनः सत्य समात्मात्मं निदासमा अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृते पुत्रो बहुशिराभ्रुर्विश्वयोनिशुचिश्रवा अमृत चातुरात्मानुर्वरारोह महात्मा सर्वदा सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्याङ्गो वेदाङ्गो वेदवित्कवि लोकारक्षातुराध्यक्ष परमाध्यक्ष प्रजागृह चतुरात्मा चतुर्व्यूह चतुर्दंश चतुर्भुज राजष्णोर्भोजनं भोक्ता विष्णुर्जगदादय अनुगो विजयो जेता विश्वयोनि पुनर्वसो उपेन्द्रो वामनः भ्रांशु अमोघ सुचिरुचितः अचिन्द्र सङ्गः स्वर्गो धिरात्मा नियमो यमः वेद्यो वैद्यसदा योगी वीरः माधवो मधो अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्य महाशक्तिर्महानिधिः अन्यस्वभूषीमा समेयात्मा महासदे। सिद्धेश्वासो वर्ता श्रीनिवासास्ताङ्गे अनिरुद्धानन्दो गोविन्दो गोविदाम्बदे मरीचे दमनो हंसा सुवर्णो भुजगत्तमः हिरण्यनाभ सुधवा पद्मनाभ प्रजापते अमृतो सर्वदिक्सिंह सन्दाता सञ्जमान स्थिरः अजो अजो धर्मशनाशास्ता विश्वात्मा सुधार्यः गुरुर्गुरुतमोदान सत्यसत्पराक्रमः निमिषो निमिषत्रग्नि वासस्थली हृयारति अग्निर्गामी शिवा न्यायो नीरा समीरणः सहस्रमूर्धा विश्वात्मा सहस्राख्या सहस्रभाग आवर्तनोन्वृत्तात्मा समृद्धः सम्भ्रमणः अहः वाणी अनिलोधर्मैहरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुवो तत्कर्ता तत्कृतः नारायणो नरः असंज्ञेयो प्रमेयात्मा विशिक्षशिक्षे सिद्धाय सिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपरवा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजोदरधरो वाग्मी महेन्द्रो वसुदोवधो नेकरो गौरनिरूपा सवे विष्टः प्रकाशनः ओजस्तेजो गिरिधरा प्रकाशात्मा प्रदामनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करचुरिः अमृतांशोद्भो वामो शशिबिन्दो सुरेश्वरः औषधं जगदा सेदो सत्यधर्मपराक्रमः भूतभव्यभवन्नादः भवनः पावनः कामः कामकृतकान्तः कामः कामृतप्रभो युगादिकृतियुगे अदृश्यवक्तरूपस्य सहस्रचिदनन्दजे इष्टो विशिष्टशिष्टेश षण्डेन वशोर्जा क्रोधाशोर्कृतकर्ता विश्वबाहुर्महीधरः अच्युतः प्रकृतः प्राणः प्राणितो वा स्वामिज अपामङ्गलदिष्टानां मा प्रमथ प्रतिष्ठितः स्कन्दस्कन्दरो दुर्यो वरदो वा युवानः वासुदेवो प्रियध्वानो राजदेव पुरन्दरः अशोक ताराकार शूर चौर अनुकूला सदावर्ता पद्मी पद्मनिवेक्षणः पद्मनाभरविन्दाक्ष पद्मगर्भ शरीरवेद महानिर्वृद्धो वृत्तात्मा महत्तो गरुडध्वज अतुल सर्वो भीम संयज्ञो हरिधरै सर्वलक्षण लक्षण्यो लक्ष्मीवान् सुपतिञ्जयः विक्षरो रोहितो मालो हेतुर्रामोधरसरः महीधरो महाभागो वेगवान् विधासुनः उद्भवो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसाय व्यवस्थान संस्थान स्थान ध्रुव करणदे परमस्पष्ट दुष्ट पुष्ट शुभेक्षणः राम विराम विरजो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मदुत्तमः वैकुण्ठ पुरुष प्राण प्राणदा प्रणवभृतो हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्वक्षुः ऋतुस्पर्शमहाकालः परमेशी परिग्रह उग्र संवत्सरो दक्ष विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानः समानमीजमव्यम् अर्धो महाकोश महाभोगो महाधनः अनिर्विन्नास्तविष्टो भो धर्मयोगो महामतः नक्षत्रुणेर्नक्षत्रे क्षमक्षामः समीहनः यज्ञ इज्जो महेजश्च क्रतुसत्रं सदाञ्जलि सर्वदर्श निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृता सुमुख सूक्ष्मा सुघोषा सुधाचरे मनोहरो चक्रोद वीरबाहुर्धारणः स्वामः सुवर्षो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मकृद्धर्मे सदसच्छरमक्षरम् अभिज्ञादासहस्रांशो विधाता लक्षणः नमस्ते मे सत्त्वस्त भिन्नो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरो उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतवृद्भोक्ता कविन्द्रो भूरिदक्षिणः सोमगोमृतः सोम पुरुषितपुरुषोत्तमः विनियोजय सत्यसन्धो दाचार्या चातुराम्बरे जीवो विनयिता साक्षी मुकुन्दो विक्रमा अम्भो निरनन्तात्मा महोदधिशयोऽन्तकः अजो महाराजामाभोजिता मृता प्रमोदनः आनन्दो नन्दनो नन्द सप्तधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मे धनीपति श्रीपदस्त्रिदशादक्ष महाशृङ्गक्रान्ते महावराहो गोविन्द सुषेण गणकाङ्गदे गुह्यो गवीरो गहनो गुप्तश्चक्रकदाधरः। वेदासां कृष्ण दृढशङ्ख सुनक्षिता वरुणो वारुणो वृक्षा पुष्कराच महामनाः भगवान् भगवान् वनमालि हलागः आदित्य ज्योतिरादित्य सहिष्णु सत्तमः परशो दारुणोदरविनप्तल दिविस्पि सर्वधृतिव्यासो वाचस्पति योनिजः साम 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 निर्माणं भिषजं विष सन्न्यासक्षमा शान्तो निष्ठा शान्तिदायनं सुमाशान्ता कुमुदा धूलिषः रोहितो गोपतिर्गोप्ता वृषभाग्यो वृषप्रियः अनिर्वर्तेन वृत्तात्मा संक्षेपाश्यमपक्षिव श्रीवत्सलक्षा श्रीवास श्रीपदे श्रीभदाम्बरः श्रीध श्रीश श्रीनिवास श्रीनिधि श्रीविवामना श्रीधर श्रीकया श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छाशून्यष्टानन्द नन्दर्जो गर्गणेश्वरः विजितात्मा विधेयात्मा सत्योत्तिष्ठन् संशयः सुदीर्ण सर्वतश्चक्षुरणीशा शासनस्थिरः भूषयो भूषणो भूतिरशोकः शोकनाशनः अर्चिष्मान् शोधनः अनिवृत्तो प्रतिरथः प्रद्युम्नो मृतवित्तमः कारणीवीर शूर शौर्यजनेश्वरः रोगात्मा त्रिलोकेशः केशभाग्यशिवा हरिः कामदेवः कामबालः कामी कान्तरागमः आनन्दस्वपूर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मन्द्रो ब्रह्मदुर्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महासमो महाकर्मा महातेजा महोरगः महास्तर महायज्ञ महायज्ञो महाभिः सव्यास्तवप्रियः स्तोत्रं स्तुतिस्तोतारप्रियः पूर्णः पुरैता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसु वसुमनाभिः सद्गति सद्गति सद्दा सद्भूति सद्परायणः शूरसेनो यदो श्रेष्ठ सन्निवास सूयामुनः भूतावासो वासुदेवः सर्वासु नियोगः दर्भः दर्पदो दृप्तो दुर्धरोधाभिराजितः विश्वमूर्तिर्महामूर्तिः नित्यमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तागतमूर्तिषुदानः एकोनैकाकवादास्यं यत्तत्पदमनुत्तमम् लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदे वीरः विष्माशून्यो गीताशीरजलच्चलः अमानि मानदो मानो लोकस्वामी त्रिलोकदे सुमेधाधन्य सत्यमेधाधराधरः तेजो वृषोद्गीधरः सर्वशस्त्रपिताम्बरः प्रग्रहो निग्रहो वज्रो नैकशृङ्गो विराग्रजः चतुर्मूर्ते चतुर्बाहो चतुर्व्यूहश्चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेदविदेकवा समामरतो निवृत्तात्मा दुर्जयो दुरविक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरार्यः शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाम सुलोचनः अर्को वाससने शृङ्गी जयन्ता कर्विजय् सुवर्णबिन्दु रक्षोभ्य सर्वभागीश्वरेश्वरः महापदो महाकर्तो महाभूतो महादेः कुमुदा सुन्दरा सुन्दा भर्जन्यः ब्राह्मणिला अमृतां सोमर्तभो सर्वज्ञ सर्वतोमुदा सुलभ सुहृदा सिद्ध शत्रुजिच्छत्रुदापनः यक्रोधो सुन्दरो स्वस्त चाणूराङ्गनिषूदनः सहस्राक्षी सप्तजीवा सप्तैरा सप्तवाहनः अमूर्तिरनघो सिद्धो भयकृतभयनाशनः अमूर्भयकृशस्थूलो गुणभृङ्गिर्गुणो महान् अद्रदा स्वद्रदा स्वास्य ब्राह्मंशो वंशवर्धनः भारभृतो योगी योगीश सर्वदामदः आश्रमाश्रमः क्षामः गुणो वा युवानः धनुर्धरो धनुर्वेदो दण्डो धनुदानवः अपराजिता शवसो नियन्तार्यमोयमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियारोह प्रीतिवर्णनः ध्याय जगतिर्ज्योति सूचिर्हुर्भुग्भिवो कबीर्विरोचनः सूर्य सवितारविलोचनः अनन्तोद्भुग्भोग्रासुरो निर्विलोकृतः अनिर्विण्णसहांशो लोकाभिष्ठानमद्भुतः सनातनाधनतमः कपिला कपिलब्जयः स्वस्तिदा स्वस्ति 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 भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्रेर्वित्तं व्यूरुशासनः। शब्दादिद शब्दसाक्षीर सर्वरिकरः अक्रूरपेशलो दक्षो दक्षिणाक्षमरामरः नित्यप्रमाविधवय पुण्यश्रवणकीर्तनः उत्तारो दुष्कृतिः पुण्यो दुष्टप्रणाशनः वीरारत्नासिन्ध जीवनामयवसुधा अनन्तरोगो नन्द श्री यदमन्योर्भयावः चतुरस्रोकवीरात्मा मृदिशो व्याधिशो दिशा अनावेर्भूर्भुवो लक्ष्मी सुविरो रुचिराङ्गः जन्मो जनजनमादि भीमो भीमपराक्रमः आरामी योदाता पुष्पः च प्रजाकरः ऊर्ध्वसद्राचारः मानवः प्रणवापनः समानं ब्राह्मणीयः प्राणमुद्राणहीनः सत्यं तत्त्वतेजात्मा जन्म मृत्युजरादिगा भूर्भुवः स्वस्तरुकारः सविता प्रविदामः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृति यज्ञभुक् यज्ञसाधना यज्ञाङ्गकृति यज्ञगुह्यमन्नमन्नादेव च आत्मयो निशं जातो वैखानासामगायना देवकी नन्दनः स्रष्टा श्रीदीश पापनाशनः शङ्खभृन्नन्दकी चक्रे शाङ्गधन्वाधराधरा तथान्नपाणिरक्षोभ्य सर्वग्रहणायुध शङ्खभृन्नन्दकी चक्रे शाङ्गधन्वाधराधरा तथान्नपाणिरक्षोभ्य सर्वग्रहणायुध श्रीसहस्रनाय ॐ नमः वनमालिकदीशाङ्गी शङ्गी चक्रे जलन्दगी श्रीमान्नारायणो विष्णु वासुदेवो निरक्षतो वनमालिकदीशाङ्गी शङ्गी चक्रे जलन्दगी श्रीमान् नारायणो विष्णु वासुदेवो निरक्षतो श्रीवासुदेवो निरक्षतो ॐ नमः इतीदं गीतनीयस्य केशवस्य महात्मनः नाम्नां भद्रं विद्यानामशेषेण प्रकीर्तितं य इदं शृणुयान् नित्यं यश्चापि परगीतये नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेह च मानवः वेदान्तको ब्राह्मणो स्यात् क्षत्रियो विजयी भवेत् वैश्यो धर्मं वृद्ध जातूद्रः सुखमुवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चापमाप्नुयात् कामान् वाप्नुयात् स्वामी प्रजार्थे चाप्नुयात् प्रजा भक्तिमान् यः सुशिष्टद्गणमानस भद्रं वासुदेवस्य नाम्नां एतत् यशः प्राप्नोति विपुलं व्याधिप्राधानमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यन्ते यश्चमिन्द्रे अवद्यरोगो श्रीमान् बलरूपमुदान्वितः रोगातो मुच्यते रोगाद्भद्रो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येतापन्नयापदः दुर्गान्नतीतरत्यागो पुरुष पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाख्यो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं त्वमदीयानां श्रद्धा भक्तिसमन्वितः युज्येतात्मसुरक्षान्ते श्रीस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं लोभो नास्वामति भवन्तयत पुण्यानां भक्तानां पुरुषोत्तमे द्यौ सच्चन्द्रागनक्षत्रं बन्धुशोभुर्मागधि वासुदेव स वीरेण पितृदानि महात्मनः असुरासुरगन्धर्वं जयक्षोरगराक्षसम् जगद्वशेव तदेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं गति वासुदेवात्मकाम्याहो क्षेत्रं क्षेत्रज एव च सर्वागमानमाचार प्रथमं परिकल्पितः आचार प्रभो धर्मो धर्मस्य प्रभुरक्षितः ऋषे पितरः देवा महाभूतानि दातः जङ्गमाङ्गमञ्चेदं जगन्नारायणोद्भवम् योगज्ञानदासाङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दन एको विष्णुर्महद्भूतं बृहद्भूतान्येकः त्रिलोकान् व्यापभूतात्मा भुङ्क्ते विश्वभुगव्यय इममस्तवं भगवतो विष्णोर्ध्यासेन कीर्तम् पठेत्यै चेत् पुरुष श्रेयप्राप्तिं सुखानि च विश्वेश्वरमजं देवं जगता भवाप्ययम् भजन्ति ये पुष्कराक्षं नो ते यान्ति पराभवम् नो ते यान्ति पराभवम्। ॐ नमः अर्जुन उवाच पद्मपत्रे विशाला च पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां राजा भवति नाथः। श्रीभगवानुवाच यो मां स्वमेकेन श्लोकेन श्रुतिरेव न संशयः ॐ नमः इति वासुदेवस्य वासुदेवे जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्युवाच तेनोपायेन यमुना विष्णो नाम सहस्रकम् तत्पते पण्डितं नित्यं श्रोतुमिच्छाम्यहं श्रीश्वरुवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम मनोरमे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम मनोरमे श्रीराम नाम मनोरमे ॐ नमः इति ब्रह्मोवाच नमो स्मरन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरवाहने सहस्रनामे पुरुषाय शाश्वते सहस्रकोटियुगधारणे नमः सहस्रकोटियुगधारणे नमः ॐ नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा भूतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां विद्यायुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ताभिषण्णाभिलाषभीता घोरेषु चक्रादिषु सङ्कीर्तनारायणमात्रं विमोक्तदुःखा सुखिनो भवन्तु। आर्ताभिषण्णाभिलाषभीता घोरेषु चक्रादिषु सङ्कीर्तनारायण सहस्रमात्रं विमोक्तदुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ विष्णवे नमः विष्णवे नमः विष्णवे नमः। भूयेदे।